ॐ कुबेराय नमः। ॐ धनदाय नमः। ॐ श्रीमते नमः। ॐ यक्षेशाय नमः। ॐ गुह्यकेश्वराय नमः। ॐ निधीशाय नमः। ॐ शङ्करसखाय नमः। ॐ महालक्ष्मीनिवासभुवे नमः। ॐ महापद्मनिधीशाय नमः। ॐ पूर्णाय नमः। ॐ पद्मनिधीश्वराय नमः। ॐ शङ्ख्याख्यनिधिनाथाय नमः। ॐ मकराख्यनिधिप्रियाय नमः। ॐ सुकच्छपाख्यनिधीशाय नमः। ॐ मुकुन्दनिधिनायकाय नमः। ॐ कुन्दाख्यनिधिनाथाय नमः। ॐ नीलनित्याधिपाय नमः। ॐ महते नमः। ॐ वरनिधिदीपाय नमः। ॐ पूज्याय नमः। ॐ लक्ष्मीसाम्राज्यदायकाय नमः। ॐ ईलपीलापत्याय नमः। ॐ कोशाधीशाय नमः। ॐ कुलोचिताय नमः। ॐ अश्वारूढाय नमः। ॐ विश्ववन्द्याय नमः। ॐ विशेषज्ञाय नमः। ॐ विशारदाय नमः। ॐ नलकुबरनाथाय नमः। ॐ मणिग्रीवपित्रे नमः। ॐ गूढमन्त्राय नमः। ॐ वैश्रवणाय नमः। ॐ चित्रलेखामनःप्रियाय नमः। ॐ एकपिनायकाय नमः। ॐ अलकाधीशाय नमः। ॐ पौलस्त्याय नमः। ॐ नरवाहनाय नमः। ॐ कैलासशैलनिलयाय नमः। ॐ राज्यदाय नमः। ॐ रावणाग्रजाय नमः। ॐ चित्रचैत्ररथाय नमः। ॐ उद्यानविहाराय नमः। ॐ विहारसुकुतूहलाय नमः। ॐ महोत्सहाय नमः। ॐ महाप्राज्ञाय नमः। ॐ सदापुष्पकवाहनाय नमः। ॐ सार्वभौमाय नमः। ॐ अङ्गनाथाय नमः। ॐ सोमाय नमः। ॐ सौम्यादिकेश्वराय नमः। ॐ पुण्यात्मने नमः। ॐ पुरुहूतश्रियै नमः। ॐ सर्वपुण्यजनेश्वराय नमः। ॐ नित्यकीर्तये नमः। ॐ निधिवेत्रे नमः। ॐ लङ्काप्राक्तननायकाय नमः। ॐ यक्षिणीवृताय नमः। ॐ यक्षाय नमः। ॐ परमशान्तात्मने नमः। ॐ यक्षराजे नमः। ॐ यक्षिणीहृदयाय नमः। ॐ किन्नरेश्वराय नमः। ॐ किंपुरुषनाथाय नमः। ॐ खड्गायुधाय नमः। ॐ वशिने नमः। ॐ ईशानदक्षपार्श्वस्थाय नमः। ॐ वायुवामसमाश्रयाय नमः। ॐ धर्ममार्गनिरताय नमः। ॐ धर्मसम्मुखसंस्थिताय नमः। ॐ धनाध्यक्षाय नमः। ॐ अष्टलक्ष्म्याश्रिताललयाय नमः। ॐ मनुष्यधर्मिणे नमः। ॐ सुकृतिने नमः। ॐ कोशलक्ष्मीसमाश्रिताय नमः। ॐ धनलक्ष्मीनित्यवासाय नमः। ॐ धान्यलक्ष्मीनिवासभुवे नमः। ॐ अष्टलक्ष्मीसदावासाय नमः। ॐ गजलक्ष्मीस्थिरालयाय नमः। ॐ राज्यलक्ष्मीजन्मगेहाय नमः। ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः। ॐ अखण्डैश्वर्यसंयुक्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुखाश्रयाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराशाय नमः। ॐ निरूपद्रवाय नमः। ॐ नित्यकामाय नमः। ॐ निराकाङ्क्षाय नमः। ॐ निरुपाधिकवासभुवे नमः। ॐ शान्ताय नमः। ॐ सर्वगुणोपेताय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसम्मताय नमः। ॐ सर्वाणि करुणापात्राय नमः। ॐ सदानन्दकृपालयाय नमः। ॐ गन्धर्वकुलसंसेव्याय नमः। ॐ सौगन्धिककुसुमप्रियाय नमः। ॐ स्वर्णनगरीवासाय नमः। ॐ निधिपीठसमाश्रयाय नमः। ॐ महामेरुत्तरस्थाय नमः। ॐ महर्षिगणसंस्तुताय नमः। ॐ तुष्टाय नमः। ॐ शूर्पणखाज्येष्ठाय नमः। ॐ शिवपूजारताय नमः। ॐ अनघाय नमः। ॐ राजयोगसमायुक्ताय नमः। ॐ राजशेखरपूज्याय नमः। ॐ राजराजाय नमः। ॐ कुबेराय नमः। ॐ धनदाय नमः। ॐ श्रीमते नमः। ॐ यक्षेशाय नमः। ॐ गुह्यकेश्वराय नमः। ॐ निधीशाय नमः। ॐ शङ्करसखाय नमः। ॐ महालक्ष्मीनिवासभुवे नमः। ॐ महापद्मनिधीशाय नमः। ॐ पूर्णाय नमः। ॐ पद्मनिधीश्वराय नमः। ॐ शङ्ख्याख्यनिधिनाथाय नमः। ॐ मकराख्यनिधिप्रियाय नमः। ॐ सुकच्छपाख्यनिधीशाय नमः। ॐ मुकुन्दनिधिनायकाय नमः। ॐ कुन्दाख्यनिधिनाथाय नमः। ॐ नीलनित्याधिपाय नमः। ॐ महते नमः। ॐ वरनिधिदीपाय नमः। ॐ पूज्याय नमः। ॐ लक्ष्मीसाम्राज्यदायकाय नमः। ॐ ईलपीलापत्याय नमः। ॐ कोशाधीशाय नमः। ॐ कुलोचिताय नमः। ॐ अश्वारूढाय नमः। ॐ विश्ववन्द्याय नमः। ॐ विशेषज्ञाय नमः। ॐ विशारदाय नमः। ॐ नलकुबरनाथाय नमः। ॐ मणिग्रीवपित्रे नमः। ॐ गूढमन्त्राय नमः। ॐ वैश्रवणाय नमः। ॐ चित्रलेखामनःप्रियाय नमः। ॐ एकपिनायकाय नमः। ॐ अलकाधीशाय नमः। ॐ पौलस्त्याय नमः। ॐ नरवाहनाय नमः। ॐ कैलासशैलनिलयाय नमः। ॐ राज्यदाय नमः। ॐ रावणाग्रजाय नमः। ॐ चित्रचैत्ररथाय नमः। ॐ उद्यानविहाराय नमः। ॐ विहारसुकुतूहलाय नमः। ॐ महोत्सहाय नमः। ॐ महाप्राज्ञाय नमः। ॐ सदापुष्पकवाहनाय नमः। ॐ सार्वभौमाय नमः। ॐ अङ्गनाथाय नमः। ॐ सोमाय नमः। ॐ सौम्यादिकेश्वराय नमः। ॐ पुण्यात्मने नमः। ॐ पुरुहूतश्रियै नमः। ॐ सर्वपुण्यजनेश्वराय नमः। ॐ नित्यकीर्तये नमः। ॐ निधिवेत्रे नमः। ॐ लङ्काप्राक्तननायकाय नमः। ॐ यक्षिणीवृताय नमः। ॐ यक्षाय नमः। ॐ परमशान्तात्मने नमः। ॐ यक्षराजे नमः। ॐ यक्षिणीहृदयाय नमः। ॐ किन्नरेश्वराय नमः। ॐ किं पुरुषनाथाय नमः। ॐ खड्गायुधाय वरदाय नमः। ॐ वशिने नमः। ॐ ईशानदक्षपार्श्वस्थाय नमः। ॐ वायुवामसमाश्रयाय नमः। ॐ धर्ममार्गनिरताय नमः। ॐ धर्मसम्मुख संस्थिताय नमः। ॐ धनाध्यक्षाय नमः। ॐ अष्टलक्ष्म्याश्रिताललयाय नमः। ॐ मनुष्यधर्मिणे नमः। ॐ सुकृतिने नमः। ॐ कोशलक्ष्मीसमाश्रिताय नमः। ॐ धनलक्ष्मीनित्यवासाय नमः। ॐ धान्यलक्ष्मीनिवासभुवे नमः। ॐ अष्टलक्ष्मीसदावासाय नमः। ॐ गजलक्ष्मीस्थिरालयाय नमः। ॐ राज्यलक्ष्मीजन्मगेहाय नमः। ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः। ॐ अखण्डैश्वर्यसंयुक्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुखाश्रयाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराशाय नमः। ॐ निरुपद्रवाय नमः। ॐ नित्यकामाय नमः। ॐ निराकाङ्क्षाय नमः। ॐ निरुपाधिकवासभुवे नमः। ॐ शान्ताय नमः। ॐ सर्वगुणोपेताय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसम्मताय नमः। ॐ सर्वाणि करुणापात्राय नमः। ॐ सदानन्दकृपालयाय नमः। ॐ गन्धर्वकुलसंसेव्याय नमः। ॐ सौगन्धिककुसुमप्रियाय नमः। ॐ स्वर्णनगरीवासाय नमः। ॐ निधिपीठसमाश्रयाय नमः। ॐ महामेरुत्तरस्थाय नमः। ॐ महर्षिगणसंस्तुताय नमः। ॐ तुष्टाय नमः। ॐ शूर्पणखाज्येष्ठाय नमः। ॐ शिवपूजारताय नमः। ॐ अनघाय नमः। ॐ राजयोगसमायुक्ताय नमः। ॐ राजशेखरपूज्याय नमः। ॐ राजराजाय नमः। ॐ कुबेराय नमः। ॐ धनदाय नमः। ॐ श्रीमते नमः। ॐ यक्षेशाय नमः। ॐ गुह्यकेश्वराय नमः। ॐ निधीशाय नमः। ॐ शङ्करसखाय नमः। ॐ महालक्ष्मीनिवासभुवे नमः। ॐ महापद्मनिधिशाय नमः। ॐ पूर्णाय नमः। ॐ पद्मनिधीश्वराय नमः। ॐ शङ्ख्याख्यनिधिनाथाय नमः। ॐ मकराख्यनिधिप्रियाय नमः। ॐ सुकच्छपाख्यनिधिशाय नमः। ॐ मुकुन्दनिधिनायकाय नमः। ॐ कुन्दाख्यनिधिनाथाय नमः। ॐ नीलनित्याधिपाय नमः। ॐ महते नमः। ॐ वरनिधिदीपाय नमः। ॐ पूज्याय नमः। ॐ लक्ष्मीसाम्राज्यदायकाय नमः। ॐ ईलपीलापत्याय नमः। ॐ कोशाधीशाय नमः। ॐ कुलोचिताय नमः। ॐ अश्वारूढाय नमः। ॐ विश्ववन्द्याय नमः। ॐ विशेषज्ञाय नमः। ॐ विशारदाय नमः। ॐ नलकुबरनाथाय नमः। ॐ मणिग्रीवपित्रे नमः। ॐ गूढमन्त्राय नमः। ॐ वैश्रवणाय नमः। ॐ चित्रलेखामनःप्रियाय नमः। ॐ एकपिनायकाय नमः। ॐ अलकाधीशाय नमः। ॐ पौलस्त्याय नमः। ॐ नरवाहनाय नमः। ॐ कैलासशैलनिलयाय नमः। ॐ राज्यदाय नमः। ॐ रावणाग्रजाय नमः। ॐ चित्रचैत्ररथाय नमः। ॐ उद्यानविहाराय नमः। ॐ विहारसुकुतूहलाय नमः। ॐ महोत्सहाय नमः। ॐ महाप्राज्ञाय नमः। ॐ सदापुष्पकवाहनाय नमः। ॐ सार्वभौमाय नमः। ॐ अङ्गनाथाय नमः। ॐ सोमाय नमः। ॐ सौम्यादिकेश्वराय नमः। ॐ पुण्यात्मने नमः। ॐ पुरुहूतश्रियै नमः। ॐ सर्वपुण्यजनेश्वराय नमः। ॐ नित्यकीर्तये नमः। ॐ निधिवेत्रे नमः। ॐ लङ्काप्राक्तननायकाय नमः। ॐ यक्षिणीवृताय नमः। ॐ यक्षाय नमः। ॐ परमशान्तात्मने नमः। ॐ यक्षराजे नमः। ॐ यक्षिणीहृदयाय नमः। ॐ किन्नरेश्वराय नमः। ॐ किंपुरुषनाथाय नमः। ॐ खड्गायुधाय नमः। ॐ वशिने नमः। ॐ ईशानदक्षपार्श्वस्थाय नमः। ॐ वायुवामसमाश्रयाय नमः। ॐ धर्ममार्गनिरताय नमः। ॐ धर्मसम्मुखसंस्थिताय नमः। ॐ धनाध्यक्षाय नमः। ॐ अष्टलक्ष्म्याश्रिताललयाय नमः। ॐ मनुष्यधर्मिणे नमः। ॐ सुकृतिने नमः। ॐ कोशलक्ष्मीसमाश्रिताय नमः। ॐ धनलक्ष्मीनित्यवासाय नमः। ॐ धान्यलक्ष्मीनिवासभुवे नमः। ॐ अष्टलक्ष्मीसदावासाय नमः। ॐ गजलक्ष्मीस्थिरालयाय नमः। ॐ राज्यलक्ष्मीजन्मगेहाय नमः। ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः। ॐ अखण्डैश्वर्यसंयुक्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुखाश्रयाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराशाय नमः। ॐ निरूपद्रवाय नमः। ॐ नित्यकामाय नमः। ॐ निराकाङ्क्षाय नमः। ॐ निरूपाधिकवासभुवे नमः। ॐ शान्ताय नमः। ॐ सर्वगुणोपेताय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसम्मताय नमः। ॐ सर्वाणि करुणापात्राय नमः। ॐ सदानन्दकृपालयाय नमः। ॐ गन्धर्वकुलसंसेव्याय नमः। ॐ सौगन्धिककुसुमप्रियाय नमः। ॐ स्वर्णनगरीवासाय नमः। ॐ निधिपीठसमाश्रयाय नमः। ॐ महामेरुत्तरस्थाय नमः। ॐ महर्षिगणसंस्तुताय नमः। ॐ तुष्टाय नमः। ॐ शूर्पणखाज्येष्ठाय नमः। ॐ शिवपूजारताय नमः। ॐ अनघाय नमः। ॐ राजयोगसमायुक्ताय नमः। ॐ राजशेखरपूज्याय नमः। ॐ राजराजाय नमः। ॐ कुबेराय नमः। ॐ धनदाय नमः। ॐ श्रीमते नमः। ॐ यक्षेशाय नमः। ॐ गुह्यकेश्वराय नमः। ॐ निधीशाय नमः। ॐ शङ्करसखाय नमः। ॐ महालक्ष्मीनिवासभुवे नमः। ॐ महापद्मनिधीशाय नमः। ॐ ॐ पूर्णाय नमः। ॐ पद्मनिधीश्वराय नमः। ॐ शङ्ख्याख्यनिधिनाथाय नमः। ॐ मकराख्यनिधिप्रियाय नमः। ॐ सुकच्छपाख्यनिधीशाय नमः। ॐ मुकुन्दनिधिनायकाय नमः। ॐ कुन्दाख्यनिधिनाथाय नमः। ॐ नीलनित्याधिपाय नमः। ॐ महते नमः। ॐ वरनिधिदीपाय नमः। ॐ पूज्याय नमः। ॐ लक्ष्मीसाम्राज्यदायकाय नमः। ॐ ईलपीलापत्याय नमः। ॐ कोशाधीशाय नमः। ॐ कुलोचिताय नमः। ॐ अश्वारूढाय नमः। ॐ विश्ववन्द्याय नमः। ॐ विशेषज्ञाय नमः। ॐ विशारदाय नमः। ॐ नलकुबरनाथाय नमः। ॐ मणिग्रीवपित्रे नमः। ॐ गूढमन्त्राय नमः। ॐ वैश्रवणाय नमः। ॐ चित्रलेखामनःप्रियाय नमः। ॐ एकपिनायकाय नमः। ॐ अलकाधीशाय नमः। ॐ पौलस्त्याय नमः। ॐ नरवाहनाय नमः। ॐ कैलासशैलनिलयाय नमः। ॐ राज्यदाय नमः। ॐ रावणाग्रजाय नमः। ॐ चित्रचैत्ररथाय नमः। ॐ उद्यानविहाराय नमः। ॐ विहारसुकुतूहलाय नमः। ॐ महोत्सहाय नमः। ॐ महाप्राज्ञाय नमः। ॐ सदापुष्पकवाहनाय नमः। ॐ सार्वभौमाय नमः। ॐ अङ्गनाथाय नमः। ॐ सोमाय नमः। ॐ सौम्यादिकेश्वराय नमः। ॐ पुण्यात्मने नमः। ॐ पुरुहूतश्रियै नमः। ॐ सर्वपुण्यजनेश्वराय नमः। ॐ नित्यकीर्तये नमः। ॐ निधिवेत्रे नमः। ॐ लङ्काप्राक्तननायकाय नमः। ॐ यक्षिणीवृताय नमः। ॐ यक्षाय नमः। ॐ परमशान्तात्मने नमः। ॐ यक्षराजे नमः। ॐ यक्षिणीहृदयाय नमः। ॐ किन्नरेश्वराय नमः। ॐ किंपुरुषनाथाय नमः। ॐ खड्गायुधाय नमः। ॐ वशिने नमः। ॐ ईशानदक्षपार्श्वस्थाय नमः। ॐ वायुवामसमाश्रयाय नमः। ॐ धर्ममार्गनिरताय नमः। ॐ धर्मसम्मुखसंस्थिताय नमः। ॐ धनाध्यक्षाय नमः। ॐ अष्टलक्ष्म्याश्रिताललयाय नमः। ॐ मनुष्यधर्मिणे नमः। ॐ सुकृतिने नमः। ॐ कोशलक्ष्मीसमाश्रिताय नमः। ॐ धनलक्ष्मीनित्यवासाय नमः। ॐ धान्यलक्ष्मीनिवासभुवे नमः। ॐ अष्टलक्ष्मीसदावासाय नमः। ॐ गजलक्ष्मीस्थिरालयाय नमः। ॐ राज्यलक्ष्मीजन्मगेहाय नमः। ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः। ॐ अखण्डैश्वर्यसंयुक्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुखाश्रयाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराशाय नमः। ॐ निरूपद्रवाय नमः। ॐ नित्यकामाय नमः। ॐ निराकाङ्क्षाय नमः। ॐ निरूपाधिकवासभुवे नमः। ॐ शान्ताय नमः। ॐ सर्वगुणोपेताय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसम्मताय नमः। ॐ सर्वाणि करुणापात्राय सर्वगुणोपेताय नमः। ॐ सदानन्दकृपालयाय नमः। ॐ गन्धर्वकुलसंसेव्याय नमः। ॐ सौगन्धिककुसुमप्रियाय नमः। ॐ स्वर्णनगरीवासाय नमः। ॐ निधिपीठसमाश्रयाय नमः। ॐ महामेरुत्तरस्थाय नमः। ॐ महर्षिगणसंस्तुताय नमः। ॐ तुष्टाय नमः। ॐ शूर्पणखाज्येष्ठाय नमः। ॐ शिवपूजारताय नमः। ॐ अनघाय नमः। ॐ राजयोगसमायुक्ताय नमः। ॐ राजशेखरपूज्याय नमः। ॐ राजराजाय नमः। ॐ कुबेराय नमः। ॐ धनदाय नमः। ॐ श्रीमते नमः। ॐ यक्षेशाय नमः। ॐ गुह्यकेश्वराय नमः। ॐ निधीशाय नमः। ॐ शङ्करसखाय नमः। ॐ महालक्ष्मीनिवासभुवे नमः। ॐ महापद्मनिधीशाय नमः। ॐ पूर्णाय नमः। ॐ पद्मनिधीश्वराय नमः। ॐ शङ्ख्याख्यनिधिनाथाय नमः। ॐ मकराख्यनिधिप्रियाय नमः। ॐ सुकच्छपाख्यनिधीशाय नमः। ॐ मुकुन्दनिधिनायकाय नमः। ॐ कुन्दाख्यनिधिनाथाय नमः। ॐ नीलनित्याधिपाय नमः। ॐ महते नमः। ॐ वरनिधिदीपाय नमः। ॐ पूज्याय नमः। ॐ लक्ष्मीसाम्राज्यदायकाय नमः। ॐ ईलपीलापत्याय नमः। ॐ कोशाधीशाय नमः। ॐ कुलोचिताय नमः। ॐ अश्वारूढाय नमः। ॐ विश्ववन्द्याय नमः। ॐ विशेषज्ञाय नमः। ॐ विशारदाय नमः। ॐ नलकुबरनाथाय नमः। ॐ मणिग्रीवपित्रे नमः। ॐ गूढमन्त्राय नमः। ॐ वैश्रवणाय नमः। ॐ चित्रलेखामनःप्रियाय नमः। ॐ एकपिनायकाय नमः। ॐ अलकाधीशाय नमः। ॐ पौलस्त्याय नमः। ॐ नरवाहनाय नमः। ॐ कैलासशैलनिलयाय नमः। ॐ राज्यदाय नमः। ॐ रावणाग्रजाय नमः। ॐ चित्रचैत्ररथाय नमः। ॐ उद्यानविहाराय नमः। ॐ विहारसुकुतूहलाय नमः। ॐ महोत्सहाय नमः। ॐ महाप्राज्ञाय नमः। ॐ सदापुष्पकवाहनाय नमः। ॐ सार्वभौमाय नमः। ॐ अङ्गनाथाय नमः। ॐ सोमाय नमः। ॐ सौम्यादिकेश्वराय नमः। ॐ पुण्यात्मने नमः। ॐ पुरुहूतश्रियै नमः। ॐ सर्वपुण्यजनेश्वराय नमः। ॐ नित्यकीर्तये नमः। ॐ निधिवेत्रे नमः। ॐ लङ्काप्राक्तननायकाय नमः। ॐ यक्षिणीवृताय नमः। ॐ यक्षाय नमः। ॐ परमशान्तात्मने नमः। ॐ यक्षराजे नमः। ॐ यक्षिणीहृदयाय नमः। ॐ किन्नरेश्वराय नमः। ॐ किंपुरुषनाथाय नमः। ॐ खड्गायुधाय नमः। ॐ वशिने नमः। ॐ ईशानदक्षपार्श्वस्थाय नमः। ॐ वायुवामसमाश्रयाय नमः। ॐ धर्ममार्गनिवासाय धर्मनिरताय नमः। ॐ धर्मसम्मुख संस्थिताय नमः। ॐ धनाध्यक्षाय नमः। ॐ अष्टलक्ष्म्याश्रिताललयाय नमः। ॐ मनुष्यधर्मिणे नमः। ॐ सुकृतिने नमः। ॐ कोशलक्ष्मीसमाश्रिताय नमः। ॐ धनलक्ष्मीनित्यवासाय नमः। ॐ धान्यलक्ष्मीनिवासभुवे नमः। ॐ अष्टलक्ष्मी सदावासाय नमः। ॐ गजलक्ष्मीस्थिरालयाय नमः। ॐ राज्यलक्ष्मीजन्मगेहाय नमः। ॐ धैर्यलक्ष्मीकृपाश्रयाय नमः। ॐ अखण्डैश्वर्यसंयुक्ताय नमः। ॐ नित्यानन्दाय नमः। ॐ सुखाश्रयाय नमः। ॐ नित्यतृप्ताय नमः। ॐ निराशाय नमः। ॐ निरूपद्रवाय नमः। ॐ नित्यकामाय नमः। ॐ निराकाङ्क्षाय नमः। ॐ निरूपाधिकवासभुवे नमः। ॐ शान्ताय नमः। ॐ सर्वगुणोपेताय नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसम्मताय नमः। ॐ सर्वाणि करुणापात्राय नमः। ॐ सदानन्दकृपालयाय नमः। ॐ गन्धर्वकुलसंसेव्याय नमः। ॐ सौगन्धिककुसुमप्रियाय नमः। ॐ स्वर्णनगरीवासाय नमः। ॐ निधिपीठसमाश्रयाय नमः। ॐ महामेरुत्तरस्थाय नमः। ॐ महर्षिगणसंस्तुताय नमः। ॐ तुष्टाय नमः। ॐ शूर्पणखाज्येष्ठाय नमः। ॐ शिवपूजारताय नमः। ॐ अनघाय नमः। ॐ राजयोगसमायुक्ताय नमः। ॐ राजशेखरपूज्याय नमः। ॐ राजराजाय नमः।